Chapter 20 Mudranam Dhanam Proktam. Introduction. Dharma, that is pity, Artha, that is wealth, Kama, that is desire, and Moksha, that is salvation, are believed to be the four Purusharths of human life. Wealth includes all the necessary articles, that is object, such as food, cloth, animals, house. All these articles are one type of wealth. Money wealth is also included in the list of goals of human life. In the ancient time, one person mostly worked, remained engaged in the production of one thing. After that, when he needed some other object, that is article, he for that gave to somebody the objects, that is articles, that he produced. Thus, an article was exchanged for an article. This system is known as barter system. With the passage of time, a particular object was accepted as the symbol or medium of exchange and the articles were transmitted through it. Out of these symbols or medium of exchange, currency has become most popular and successful. Thus, this currency is also one type of wealth. Bharat, that is India, has always remained in the forefront from the ancient time in, that is imagining, thinking about the currency of variety. Pages of history give a proof of the fact that in no country so many varieties of currency became popular as many as in India. During that period, these currencies were metal currencies, that is, made of metal. After that, approximately in 18th-19th century, paper currency came into existence. The present lesson is about this currency. In order to see that no replica of the currency that is widely used is not made, some secret arrangements are made. This lesson is structured to familiarize those arrangements. शिष्यः गुरुवर्या सादरं नमो नमः. गुरु वर्तताम्. शिष्यः अद्य मया एकं पद्यं पठितम्. यस्यास्ति मुद्रा स नरः कुलीनः च एव विद्वानश्च च माननीयः. स एव नेता स च रक्षणीयः. सर्वे गुणाः ताम्नुयान्ति लोके. अस्य पद्यस्य तात्पर्यं ज्ञातुमिच्छामि. गुरुः साधु शिष्य साधु. अस्मिन् पद्ये मुद्रायाः महत्त्वं प्रतिपादितमस्ति. शिष्यः गुरुवः केयं मुद्रा इति. गुरुः शृणु शिष्य. मुद्रानां धनं प्रोक्तं विनिमयस्य साधनं धातुमयी तथा चान्या कर्गजजा प्रकीर्तिता. शिष्यः एतयोः प्राचीनतरा का. गुरुः धातुमयी मुद्रा प्राचीनतरा अस्ति. कार्गजी मुद्रा तु अर्वाचीना. विनिमयस्य साधनत्वे धातुमयाः मुद्रायाः प्रयोगः भारतवर्षे प्रायः सार्धद्विसहस्रवर्षेभ्यः प्रचलति. प्राचीनकाले एताः मुद्राः सुवर्णमयी, रजतमयी, ताम्रमयी चेति विविधाः आसन्. परन्तु तदानीं कार्गज्यः मुद्राः प्रचलिताः न आसन्. शिष्यः गुरुवर्य एतयोः कस्मा मुद्रा अधिकम् उपयुक्ता अस्ति. गुरुः वत्स एतयोः धातुमयी मुद्रा अधिकम् उपयुक्ता अस्ति. शिष्यः कथम्. अत्र बहूनि कारणानि सन्ति. तद्यथा धातुमयी मुद्रा शीघ्रं विनष्टा न भवति. इयं जले निमग्ना अपि तथैव तिष्ठति. तैलस्य संपर्कादपि अस्याः उपरि कोऽपि प्रभावः न भवति. स्वल्पात् अग्ने इयं सरलतया रक्षितुं शक्यते. अथ च देशे विदेशे च अनया धातुमयी मुद्रया विनिमयः कर्तुं शक्यते. यतो हि तत्र धातोः मूल्यं सर्वत्र समानतया स्वीक्रियते. शिष्यः एवं स्थिते किमर्थं कागजी मुद्रा प्रचलिता जाता. गुरुः धातोः मूल्यं सर्वदा सर्वत्र समानं न भवति. यदा धातुमयी मुद्रा स्वकीयात् निर्धारितात् मूल्यात् अधिकं मूल्यं ददाति तदा जनाः ता संगृह्य तिष्ठन्ति. ततः मुद्रायाः तीव्रा आवश्यकता जने अनुभूयते. यदा निर्धारिताः मुद्राः न प्राप्यन्ते तदा स्वाभाविकमेतत् यत् कश्चित् अन्यः उपायः करणीयः एव. तस्मात् आधुनिके काले कार्गजी मुद्रा व्यवह्रियते. शिष्यः मान्यः गुरवः कार्गजी मुद्रायाः अपरपि कश्चित् विशेषः.
गुरुः धातुमयी मुद्राः भारसहिता भवन्ति कार्गजी मुद्राः भाररहिता भवन्ति अतः कार्गजी मुद्राणां वहनं सर्वथा सुकरं भवति आर्थिक व्यवहारे च सारल्यम भवति शिष्यः कार्गजी मुद्राया प्रतिकृतिकरणमपि शरल्यता कर्तुं शक्यते तेन दुर्जनाः तस्य प्रतिकृतिं विरच्य व्यवहारं कुर्वन्ति चेत् महती हानिः भवति गुरुः हानिस्तु भवत्येव वस्तुतः तादृशं कर्म कस्यचित् देशस्य आर्थिकी व्यवस्था करणे पातयितुं शक्नोति तादृशं न भवेत् इत्यतः कार्गजी मुद्रायां कश्चिद् विशेषः क्रियते शिष्यः कस्तत्र विशेषः भवति गुरुः साम्प्रतिक व्यवहारे रूप्यकमाज्ञा या कार्गजी मुद्रा प्रचलिता अस्ति तस्यां शासने बहूनि कूटस्थानानि स्थापितानि सन्ति तद्यथा सत्रूप्यकस्य तदधिकरूप्यकस्य च कर्गमजया भारतीयायां मुद्रायां चलचिह्नं सुरक्षासूत्रम् उद्गतमुद्रणम् अदृश्यं चिह्नं सूक्ष्माक्षरलेखः चेति प्रतिकृतिकर्तारः एतान् विशेषान् प्रतिकृषितुं कर्तुं न प्रभवन्ति शिष्यः साधु भगवान् साधु भवन्भिः शक्य प्रबोधिता वयम् अस्माभिः सर्वे देशवासिभिः कार्गजी मुद्रायां वर्तमानाः एते सर्वे विशेषाः विशेषतः अवगन्तव्या येन वास्तविकी कृत्रिमा च मुद्रां वयं सरलतया अवगन्तुं शक्नुयामः किं नियत् भारतीयः जनेः सर्वे कागर्जी रूप्यके स्थितः विज्ञात्व्यः विशोस्त्र स्थापितः शासनेन यः अस्याः ज्ञात्वा विशेषं तु परान् सर्वाच बोधयेत् तदेव रूप्यकस्यास्य प्रतिकृतिर्न सम्भवेत्